श्री नाग पंचमी स्तोत्र ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च
नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रसातले च ये सर्पाः अनंतादि महाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रसातले च ये सर्पाः अनंतादि महाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा धर्मलोके च ये सर्पाः
वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः
प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः। प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः। प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः। प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः
प्रीता प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाही स्वर्गं च ये च समाश्रिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाही स्वर्गं च ये च समाश्रिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः।
नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाही स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ब्रह्मलोके च ये सर्पाः शेषनागः पुरोगमाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाही स्वर्गं च ये च समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा ग्रामे वा यदि वारण्ये
ये सर्पः प्रचरन्ति च नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नः सन्तु मे सदा।